गायत्री तत्वमाला स्तोत्रं प्रारम्भम्। अस्य श्री गायत्री तत्वमाला मंत्रस्य विश्वामित्र ऋषिः अनुष्टुप् छन्दः परमात्मा देवता हलो बीजानि स्वरा शक्तयः अव्यक्तं कीलकं मम समस्त पापक्षयार्थे श्री गायत्री मूलमन्त्र जपे विनियोगः चतुर्विश्वन्ति तत्त्वानां यदेकं तत्त्वमुत्तमम् अनुपादि परं ब्रह्म तत्परं ज्योतिरोमिति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्यै प्रकृतिलीसस्य तत्परं ज्योतिरोमिति तदित्यादि पदधैर्याच्यं परमं पदमव्ययम् अभेदत्वं प्रदातस्य तत्परं ज्योतिरोमिति यस्य मायांशभागेन जगदुत्पद्यते किलं तस्य सर्वोत्तमं रूपमरूपस्यापि धीमहि यं न पश्यन्ति परमं पश्यन्तोऽपि दिवौकसः तं भूता किल देवं तु सुवर्णमुपदपदादमतं यदंशः प्रेरितो जन्तुः कर्मपाशनियन्त्रितः आजन्मकृतपापानामपहन्ता द्विजन्मनाम् इदं महामुनिप्रोक्तं गायत्री तत्त्वमुत्तमं यः पठेत् परया भक्त्या स याति परमां गतिम् सर्ववेदपुराणेषु साङ्गोपाङ्गेषु यत्फलं सकृदस्य जपादेव तत्फलं प्राप्नुयान्नरः अभक्ष्य भक्षणात् पुदो भवति अगम्यगामनत्पुतो भवति सर्वपापेभ्यः पूतो भवति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायमदीयानो दिवसकृतं पापं नाशयति मध्यं दिनमुपयुञ्जानो सत्प्रतिग्रहादिभ्यो मुक्तो भवति अनुपप्लवं पुरुषार्थमभिवदन्ति यं यं काममभिध्यायति तत्तदेवाप्नोति पुत्रपौत्रान् कीर्ति सौभाग्यांशो फलभतो सर्वभूतात्मामितो देहान्तो तद्विशिष्टो गायत्र्या परमं पदमवाप्नोति इति श्रीवेदसारे श्री गायत्री तत्वमाला मंत्रं समाप्तम्।